एकादशोऽध्यायः ध्यानम्। ॐ बालरविद्युतिमिन्दुकिरीटां तुङ्गकुचां नयनत्रययुक्तां स्मेरमुखीं वरदाङ्कुशपाशाभीतिकरां प्रभजे भुवनेशीम्। ॐ बालारविद्युतिमिन्दुकिरीटां तुङ्गकुचां नयनत्रययुक्तां स्मेरमुखीं वरदाङ्कुशपाशाभीतिकरां प्रभजे भुवनेशीम्। ॐ ऋषिरुवाच देव्या हते तत्र महासुरेन्द्रे सेन्द्राः सुरा वह्निपुरोगमास्ताम् कात्यायनीं तुष्टुवुरुष्टलाभाद् विकाशिवक्त्राब्जविकाशिताशाः। देव्या हते तत्र महासुरेन्द्रे सेन्द्रासुरा वह्निपुरोगमास्ताम् कात्यायनीं तुष्टुवुरुष्टलाभाद् विकाशिताशाः। देवी प्रपन्नार्ति हरे प्रसीद प्रसीद मातर्जगतोऽखिलस्य। देवी प्रपन्नार्ति हरे प्रसीद प्रसीद मातर्जगतोऽखिलस्य। प्रसीद विश्वेश्वरी पाहि विश्वं त्वमीश्वरी देवी चराचरस्य। आधारभूता जगत्स्त्वमेका महीस्वरूपेण यतः स्थितासि। अपां स्वरूपस्थितया त्वयैत् दाप्यायते कृत्स्नमलङ्घ्य वीर्ये। आधारभूता जगत्स्त्वमेका महीस्वरूपेण यतः स्थितासि। अपां स्वरूपस्थितया त्वयैत् दाप्यायते कृत्स्नमलङ्घ्य वीर्ये। त्वं वैष्णवी शक्तिरनन्तवीर्यो विश्वस्य बीजं परमासि माया। सम्मोहितं देवी समस्तमेतत् त्वं वै प्रसन्ना भुवि मुक्तिहेतुः। त्वं वैष्णवी शक्तिरनन्तवीर्या विश्वस्य बीजं परमासि माया। सम्मोहितं देवी समस्तमेतत् त्वं वै प्रसन्ना भुवि मुक्तिहेतुः। विद्याः समस्तास्त्वव देवी भेदाः स्त्रियः समस्ताः सकला जगत्सु। त्वयैकया पूरितमम्ब यतैत् का ते स्तुतिः स्तव्यपरा परोक्तिः। विद्या समस्तास्त्वव देवी भेदाः स्त्रियः समस्ताः सकला जगत्सु। त्वयैकया पूरितमम्ब यैतत् का ते स्तुतिस्तव्यपरा परोक्तिः। सर्वभूता यदा देवी स्वर्गमुक्तिप्रदायिनी त्वं सुता स्तुतये का वा भवन्तु परमोक्तयः। सर्वभूता यदा देवी स्वर्गमुक्तिप्रदायिनी त्वं सुता स्तुतये का वा भवन्तु परमोक्तयः। सर्वस्य बुद्धिरूपेण जनस्य हृदि संस्थिते स्वर्गापवर्गदे देवी नारायणी नमोस्तुते। सर्वस्य बुद्धिरूपेण जनस्य हृदि संस्थिते स्वर्गापवर्गदे देवी नारायणी नमोस्तुते। कलाकाष्ठादिरूपेण परिणामप्रदायिनी विश्वस्योपरतौ शक्ते नारायणी नमोस्तुते। कलाकाष्ठादिरूपेण परिणामप्रदायिनी विश्वस्योपरतौ शक्ते नारायणी नमोस्तुते। सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोस्तुते। सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोस्तुते। सृष्टिस्थितिविनाशानां शक्तिमूर्ते सनातनी गुणाश्रये गुणमये नारायणी नमोस्तुते। सृष्टिस्थितिविनाशानां शक्तिभूते सनातनी गुणाश्रये गुणमये नारायणी नमोस्तुते। शरणागतदीनार्थ परित्राणपरायणे सर्वस्यार्ति हरे देवी नारायणी नमोस्तुते।
शरणागतदीनाथ परित्राणपरायणे सर्वस्यातिहरे देवी नारायणि नमोऽस्तुते हंसयुक्तविमानस्ते ब्रह्माणि रूपधारिणि कौशाम्भशकरिके देवी नारायणी नमोऽस्तुते हंसयुक्तविमानस्ते ब्रह्माणि रूपधारिणि कौशम्भशरिके देवी नारायणी नमोऽस्तुते त्रिशूलचन्द्राहिधरे महावृषभवाहिनी माहेश्वरी स्वरूपेण नारायणी नमोऽस्तुते त्रिशूलचन्द्राहिधरे महावृषभवाहिनी माहेश्वरी स्वरूपेण नारायणी नमोऽस्तुते मयूरकुकुटवृते महाशक्तिधरे नघे कौमारी रूपसंस्थाने नारायणी नमोऽस्तुते मयूरकुकुटवृत्ते महाशक्तिधरे नघे कौमारी रूपसंस्थाने नारायणी नमोऽस्तुते शङ्खचक्रगदाशाङ्गगृहीतपरमायुधे प्रसीद वैष्णवीरूपे नारायणी नमोऽस्तुते शङ्खचक्रगदाशाङ्गगृहीतपरमायुधे प्रसीद वैष्णवीरूपे नारायणी नमोऽस्तुते गृहीतोग्रमहाचक्रे दंष्ट्रोद्धृतवसुन्धरे वराहरूपिणी शिवे नारायणी नमोऽस्तुते गृहीतोग्रमहाचक्रे दंष्ट्रोद्धृतवसुन्धरे वराहरूपिणी शिवे नारायणी नमोऽस्तुते नृसिंहरूपेणोग्रेण हन्तुं दैत्यान् कुतोद्यमे त्रैलोक्यत्राणसहिते नारायणी नमोऽस्तुते नृसिंहरूपेणोग्रेण हन्तुं दैत्यान् कृतोद्यमे त्रैलोक्यत्राणसहिते नारायणी नमोऽस्तुते किरीटिनि महावज्रे सहस्रनयनोज्ज्वले वृत्रप्राणहरे चैन्द्रि नारायणी नमोऽस्तुते किरीटिनि महावज्रे सहस्रनयनोज्ज्वले वृत्रप्राणहरे चैन्द्रि नारायणी नमोऽस्तुते शिवदूतिस्वरूपेण हतदैत्यमहाबले घोररूपे महारावे नारायणी नमोऽस्तुते शिवदूतिस्वरूपेण हतदैत्यमहाबले घोररूपे महारावे नारायणी नमोऽस्तुते दंष्ट्राकरालवदने शिरोमालाविभूषणे चामुण्डे मुण्डमदने नारायणी नमोऽस्तुते दंष्ट्राकरालवदने शिरोमालाविभूषणे चामुण्डे मुण्डमदने नारायणी नमोऽस्तुते लक्ष्मीलज्जे महाविद्ये श्रद्धे पुष्टिस्वधे ध्रुवे महारात्रि महाविद्ये नारायणी नमोऽस्तुते लक्ष्मीलज्जे महाविद्ये श्रद्धे पुष्टिस्वधे ध्रुवे महारात्रि महाविद्ये नारायणी नमोऽस्तुते मेधे सरस्वती वरे भूति बाभ्रवि तामसी नियते त्वं प्रसीदेशे नारायणी नमोऽस्तुते मेधे सरस्वती वरे भूति बाभ्रवि तामसी नियते त्वं प्रसीदेशे नारायणी नमोऽस्तुते सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यस्त्राहिनो देवी दुर्गे देवी नमोऽस्तुते सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यस्त्राहिनो देवी दुर्गे देवी नमोऽस्तुते एतत्ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभीतिभ्यः कात्यायनी नमोऽस्तुते एतत्ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभीतिभ्यः कात्यायनी नमोऽस्तुते ज्वालाकरालमत्युग्रमशेषासुरसूदनं त्रिशूलं पातु नो भीतेर्भद्रकाली नमोऽस्तुते ज्वालाकरालमत्युग्रमशेषासुरसूदनं त्रिशूलं पातु नो भीतेर्भद्रकाली नमोऽस्तुते हिनस्ति दैत्यतेजांसि स्वनेनापूर्य या जगत्
सा घण्टा पातु नो देवी पापेभ्यो नः सुतानिव हिनस्ति दैत्यतेजांसि स्वनेनापूर्यया जगत् सा घण्टा पातु नो देवी पापेभ्यो नः सुतानिव असुरा सृग्वसा पङ्कचर्चित्तस्ते करोज्ज्वलः शुभाय खड्गौ भवतु चण्डिके त्वां नता वयम् असुरा सृग्वसा पङ्कचर्चितस्ते करोज्ज्वलः शुभाय खड्गो भवतु चण्डिके त्वां नता वयम् रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलान् भीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिता ह्याश्रयातां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलान् भीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिता ह्याश्रयातां प्रयान्ति एतत् कृतं यत्कदनं त्वयाद्य धर्मद्विषां देवी महासुराणां रूपैर्नेकैर्बहुधात्ममूर्तिं कृत्वाम्बिके तत्प्रकरोति कान्या एतत् कृतं यत्कदनं यत्त्वयाद्य धर्मद्विषां देवी महासुराणां रूपैर्नेकैर्बहुधात्ममूर्तिं कृत्वाम्बिके तत्प्रकरोति कान्या विद्यासु शास्त्रेषु विवेकदीपेष्वाद्येषु वाक्येषु चका त्वदन्या मम त्वगर्तेतिमहान्धकारे विभ्रामयत्येतदतीव विश्वम् विद्यासु शास्त्रेषु विवेकदीपेष्वाद्येषु वाक्येषु चका त्वदन्या मम त्वगर्तेतिमहान्धकारे विभ्रामयत्येतदतीव विश्वम् रक्षांसि यत्रोग्रविश्याश्च नागा यत्रारयो दस्युबलानि यत्र दावानलो यत्र तथांदिमध्ये तत्र स्थिता त्वं परिपासि विश्वम् रक्षांसि यत्रोग्रविश्यास्य नागा यत्रारयो दस्युबलानि यत्र दावानलो यत्र तथांदिमध्ये तत्र स्थिता त्वं परिपासि विश्वम् विश्वेश्वरी त्वं परिपासि विश्वं विश्वात्मिका धारयसीति विश्वं विश्वेश्वन्द्या भवति भवन्ति विश्वाश्रया ये त्वयि भक्तिनम्रः विश्वेश्वरी त्वं परिपासि विश्वं विश्वात्मिका धारयसीति विश्वं विश्वेश्ववन्द्या भवति भवन्ति विश्वाश्रया ये त्वयि भक्तिनम्रः देवी प्रसीद परिपालय नोरिभीते नृत्यं यथा सुरवधादधुनैव सद्यः पापानि सर्वजगतां प्रशमं नयाशु उत्पातपाकजनितांश्च महोपसर्गान् देवी प्रसीद परिपालय नोरिभीते नृत्यं यथा सुरवधादधुनैव सद्यः पापानि सर्वजगतां प्रशमं नयाशु उत्पातपाकजनितांश्च महोपसर्गान् प्रणतानां प्रसीद त्वं देवी विश्वार्तिहारिणी त्रैलोक्यवासिनामीडये लोकानां वरदा भव प्रणतानां प्रसीद त्वं देवी विश्वार्तिहारिणी त्रैलोक्यवासिनामीड्ये लोकानां वरदा भव देव्युवाच वरदाहं सुरगणा वरं यन्मनसेच्छत तं वृणुध्वं प्रयच्छामि जगतामुपकारकम् वरदाहं सुरगणा वरं यन्मनसेच्छत तं वृणुध्वं प्रयच्छामि जगतामुपकारकम् देव ऊचुः सर्वाबाधाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव त्वया कार्यम् अस्मद्वैरिविनाशनम् सर्वाबाधाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव त्वया कार्यम् अस्मद्वैरिविनाशनम् देव्युवाच
वैवस्वतेऽन्तरे प्राप्ते अष्टाविंशतिमे युगे शुम्भो निशुम्भश्चैवान्यावुत्पत्तस्येते महासुरौ। वैवस्वतेऽन्तरे प्राप्ते अष्टाविंशतिमे युगे शुम्भो निशुम्भश्चैवान्यावुत्पत्तस्येते महासुरौ। नन्दगोपगृहे जाता यशोदागर्भसम्भवा ततस्तौ नाशयिष्यामि विन्ध्याचलनिवासिनी। नन्दगोपगृहे जाता यशोदागर्भसम्भवा ततस्तौ नाशयिष्यामि विन्ध्याचलनिवासिनी। पुनरप्यतिरौद्रेण रूपेण पृथिवीतले अवतीर्य हनिष्यामि वैप्रचित्तांस्तु दानवान्। पुनरप्यतिरौद्रेण रूपेण पृथिवीतले अवतीर्य हनिष्यामि वैप्रचित्तांस्तु दानवान्। भक्षयन्त्याश्च तानुग्रान् वैप्रचित्तान् महासुरान्। रक्तादन्ता भविष्यन्ति दाडिमीकुसुमोपमाः। भक्षयन्त्याश्च तानुग्रान् वैप्रचित्तान् महासुरान्। रक्तादन्ता भविष्यन्ति दाडिमीकुसुमोपमाः। ततो मां देवताः स्वर्गे मर्त्यलोके च मानवाः सुवन्तो व्याहरिष्यन्ति सततं रक्तदन्तिकाम्। ततो मां देवताः स्वर्गे मर्त्यलोके च मानवाः स्तुवन्तो व्याहरिष्यन्ति सततं रक्तदन्तिकां। भूयश्च शतवार्षिक्याम् अनावृष्ट्याम् अनम्बसि मुनिभिः संस्तुता भूमौ सम्भविष्याम्य योनिजा। भूयश्च शतवार्षिक्याम् अनावृष्ट्याम् अनम्बसि मुनिभिः संस्तुता भूमौ सम्भविष्याम्य योनिजा। ततः शतेन नेत्राणां निरीक्षिष्यामि यन्मुनीन् कीर्तयिष्यन्ति मनुजः शताशीमिति मां ततः। ततः शतेन नेत्राणां निरीक्षिष्यामि यन्मुनीन् कीर्तयिष्यन्ति मनुजः शताशीमिति मां ततः। ततोऽहमखिलं लोकम् आत्मदेहसमुद्भवैः भरिष्यामि सुराः शाकैरावृष्टैः प्राणधारकैः। ततोऽहमखिलं लोकम् आत्मदेहसमुद्भवैः भरिष्यामि सुराः शाकैरावृष्टैः प्राणधारकैः। शाकम्भरीति विख्यातिं तदा यास्याम्यहं भुवि तत्रैव वदिष्यामि दुर्गमाख्यं महासुरम्। शाकम्भरीति विख्यातिं तदा यास्याम्यहं भुवि तत्रैव च वदिष्यामि दुर्गमाख्यं महासुरम्। दुर्गादेवीति विख्यातं तन्मे नाम भविष्यति पुनश्चाहं यदा भीमं रूपं कृत्वा हिमाचले। दुर्गादेवीति विख्यातं तन्मे नाम भविष्यति पुनश्चाहं यदा भीमं रूपं कृत्वा हिमाचले। रक्षांसि भक्षयिष्यामि मुनीनां त्राणकारणात् तदा मां मुन्यः सर्वे स्तोष्यन्त्यान् नम्रमूर्तयः। रक्षांसि भक्षयिष्यामि मुनीनां त्राणकारणात् तदा मां मुनयः सर्वे स्तोष्यन्त्यान् नम्रमूर्तयः। भीमादेवीति विख्यातं तन्मे नाम भविष्यति यदा ऋणाख्यस्त्रैलोक्ये महाबाधां करिष्यति। भीमादेवीति विख्यातं तन्मे नाम भविष्यति यदा ऋणाख्यस्त्रैलोक्ये महाबाधां करिष्यति। तदाहं भ्रामरं रूपं कृत्वा सङ्केय्य षड्पदं त्रैलोक्यस्य हितार्थाय वदिष्यामि महासुरम्। तदाहं भ्रामरं रूपं कृत्वा सङ्केय्य षट्पदं त्रैलोक्यस्य हितार्थाय वदिष्यामि महासुरम्। भ्रामरीति च मां लोकास्तदा स्तोषयन्ति सर्वतः
इदं यदा यदा बाधा दानवोऽथ भविष्यति भ्रामरीति च मां लोकास्तदा स्तोष्यन्ति सर्वतः इदं यदा यदा बाधा दानवोऽथ भविष्यति तदा तदा वतीर्याहं करिष्याम्यरिसंक्षयम् ओम तदा तदा वतीर्याहं करिष्यामरिसंक्षयम् ओम इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी महात्म्य देव्याः स्तुतिर्नामैकादशोऽध्यायः।